रामा रामचंद्र प्रभु रघुवंश रामा अहल्योद्धारक सुगुणाभिरामा अहल्योद्धारक सुगुणाभिरामा रावण संहार कोदंड रामा रावण संहार कोदंड रामा अयोध्या रामा पट्टाभिरामा अयोध्या रामा पट्टाभिरामा नव नव कोमल श्री सत्य रामा नव नव कोमल श्री सत्य रामा सीतापते जय जानकी रामा सीतापते जय जानकी रामा रामचंद्र प्रभु रघुवंश रामा सीतापते जय जानकी रामा अहल्योद्धारक सुगुणाभिरामा अहल्योद्धारक सुगुणाभिरामा रावण संहार कोदंड रामा रावण संहार कोदंड रामा अयोध्या रामा पट्टाभिरामा नव नव कोमल श्री सत्य रामा नव नव कोमल श्री सत्य रामा सीतापते जय जानकी रामा सीतापते जय जानकी रामा रामचंद्र प्रभु रघुवंश रामा। धन्यवादः। सुब्रह्मण्य म्यूट अस्ति। धन्यवादः महोदय। कार्यक्रमेऽस्मिन् विराजन्ते श्रीमन्तः चमूकृष्णशास्त्री महोदयाः, तान् अपि अहं कार्यक्रमेऽस्मिन् स्वागतीकरोमि। इदानीम् अहम् अद्यतनकार्यक्रमस्य मुख्यवक्तुः परिचयं दातुम् उद्यतः अस्मि। श्रीमान् विरूपाक्ष जड्डीपाल महोदयः कर्नाटकेषु लब्धजन्मा वर्तते। पूर्णप्रज्ञ विद्यापीठे, लाल बहदूर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे च विद्यावारिधिपर्यन्तम् अध्ययित। राष्ट्रीय संस्कृत संस्थाने प्रथम नियुक्तिम् अलभत अयं महोदयः। मुख्यालये अल्पं कालं स्थित्वा पुरी परिसरं गत्वा तत्र साहित्य विभागे प्रायः 5 वर्षाणि यावत् कार्यं विधायि। ततः अनन्तरं 2000 वर्षे तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठे शोध एवं प्रकाशन विभागे सहाचार्य पदव्यां नियुक्तः आचार्यः। 15 वर्षेषु बहुमूल्यं कार्यं विहितम् आचार्येण। पाण्डुलिपि विज्ञान कार्यशालाः आयोजिताः। शोध प्रबंधकेषु नवीन प्रविधीनां समावेशः आनीतः आचार्येण। तिरुपतिस्थ विद्यापीठस्य स्तरोन्नयने मुख्य भूमिका आचार्याणाम् आसीत् इति वक्तुं संशयः एव नास्ति। आचार्याणामेव कार्यकाले NAC सदस्यानां संदर्भे तत्र उत्कृष्टस्थानं विद्यापीठेन लब्धम् इति अत्र वयं स्मरणीयम् अस्मिन् संदर्भे। एवञ्च राष्ट्रीय अन्ताराष्ट्रीय
संगोष्ठिषु भागमूढ्य बहुमूल्य शोधलेखाः प्रस्तुताः आचार्येण एवञ्च कर्नाटक संस्कृत विश्वविद्यालयात् वाचस्पतिः डिलिट् इति उपाधिः अपि आचार्येण लब्धा। गदजामद इति विश्वविद्यालये विजिटिंग प्रोफेसर रूपेण इंडोनेशिया देशस्य विश्वविद्यालयस्य विजिटिंग प्रोफेसर रूपेण आचार्येण तत्र आहूतः आसीत्। एवञ्च यूजीसी एवञ्च बहुविध संस्थासु सदस्यरूपेण कार्यं निर्व्यूढवान्। एवञ्च इदानीमपि साम्प्रतं वर्तते आचार्यः। ग्रन्थलिपि एवञ्च शारदा नन्दिनागरी इत्यादीनां लिपीनां ट्यूटर अध्यापक रूपेण विख्यातः वर्तते आचार्यः। साहित्यशास्त्रे शोध प्रविधौ तालपत्र विज्ञाने विशेषज्ञः वर्तते आचार्यः। एवञ्च साम्प्रतं सान्दीपनि वेदविद्या प्रतिष्ठाने निदेशक रूपेण विराजते आचार्यः। 2017 17 उत्तर 2000 वर्षे तत्र आचार्यः प्रविष्टः वर्तते। एवञ्च ततः आरभ्य बहुविध कार्याणि आचार्यः कुर्वन्तः सन्ति। एवञ्च आचार्याणां करकमलात् उत्तमम् एकं पुस्तकं प्रकाशितम् अभवत्। भारतीय ग्रंथ संपादन शास्त्र प्रवेशिनी इति एस्.एम्. कत्रे महोदयस्य आंग्ल भाषया विरचितस्य एन इंट्रोडक्शन टू इंडियन टेक्स्चुअल क्रिटिसिज्म इत्यस्य ग्रन्थस्य अनुवादरूपोऽयं ग्रन्थः तिरुपति राष्ट्रीय संस्कृत विद्यापीठात् प्रकाशितः वर्तते। एवञ्च एषः परिचयः अत्यन्तम् अल्पज्ञेन मया ज्ञातः अंशः केवलम्। एवञ्च आचार्येण कृतः श्रमः, आचार्येण कृता सेवा बहु विशिष्टा वर्तते। इदानीम् अत्र वयं यन्निमित्तं समवेताः स्मः तस्य कार्यक्रमस्य अध्यक्षाः सन्ति श्रीमन्तः नीलकण्ठं वर्याः। अहं तान् सप्रश्रयं प्रार्थयामि। स्वागतभाषणेन आचार्यान् स्वागती विधाय एवञ्च पुल्लेल श्रीरामचन्द्र महोदयानां स्वागतं च कृत्वा तेषां लघु परिचयं विधाय अस्मान् तोषयन्तु इति अहं नीलकण्ठं महोदयं प्रार्थयामि। आचार्याः नीलकण्ठं महोदयाः। धन्यवादः सुब्रह्मण्य। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। न्यायो व्याकरणाद्वैत न्यायो व्याकरणाद्वैत वेदान्तादिषु विश्रुतम् उल्लेलान्वयसम्भूतं रामचन्द्र गुरुं भजे। सर्वेभ्यः हार्दिकं स्वागतं व्याहरामि। यथा सुब्रह्मण्येन आदौ उक्तम् अस्ति, अद्य अस्माकं गुरुचरणानाम् आचार्याणां पुल्लेल श्रीरामचन्द्रवर्याणां स्मृतिदिवसः अस्ति। मन्मथनाम संवत्सरे अधिकाषाढमासे शुक्लपक्षे अष्टम्यां तिथौ 14 दिनाङ्के जून मासस्य 14 दिनाङ्के 2015 तमे वर्षे ते दिवंगताः। पुल्लेल सत्यनारायण शास्त्री सत्यवती दंपत्योः पुत्रः अस्माकं गुरुवर्यः 23 दिनाङ्के अक्टोबर् मासस्य 23 दिनाङ्के 1927 तमे वर्षे जन्म लब्धवन्तः। बाल्ये पितृपादानां समीपे एव पञ्चकाव्यानि एवञ्च व्याकरणशास्त्रम् अधीत्य तदनन्तरं
मद्रास् ओरियेण्टल् कलाशालां प्रति गत्वा तत्र साहित्यशास्त्रे वेदान्तशास्त्रे च शिरोमणि परीक्षायाम् उत्तीर्णाः अभवन्। तदनन्तरं हैदराबादस्थ उस्मानिया विश्वविद्यालये षष्ट्युत्तर 19 वर्षे संस्कृत विभागे अध्यापकपदं प्राप्य 87 वर्षपर्यन्तं संस्कृतं संसेव्य निवृत्ताः जाताः। इदानीम् अहम् अधिकं समयं न गृह्णामि। किमर्थमिति चेत् अत्र विराजन्ते अस्माकं प्रार्थनाम् अङ्गीकृत्य अत्र सम्प्राप्ताः अस्मान् उद्बोधयितुम् आचार्य विरूपाक्ष जड्डीपाल् महाशयाः, श्रीरामचन्द्रुडु वर्यैः प्रायः 80-100 ग्रन्थानां रचनं कृतम् अस्ति। 80-100 ग्रन्थानां तत्र व्याख्यानानि वर्तन्ते, काव्यानि वर्तन्ते, नाटकम् अपि अस्ति, एवञ्च अनुवाद साहित्यम् अपि अस्ति। एवं 80-100 ग्रन्थानां रचनं कृतं तैः। बालबोधिनी इत्याख्यया इति नाम्ना तैः प्रायः 100 ग्रन्थानां कृते व्याख्यानं रचितम् अस्ति। तत्र प्रसिद्धः वाल्मीकिमहर्षेः सम्पूर्णं रामायणस्य कृते तैः व्याख्यानं लिखितम् अस्ति। 1977 वर्षे सर्वप्रथमं वक्रोक्तिजीवितस्य बालबोधिनी व्याख्या तेलुगु भाषया रचिता अस्ति तैः। तदनन्तरं प्रायः 14 साहित्यशास्त्रग्रन्थानां कृते तैः व्याख्यानं रचितम् अस्ति। 12 ग्रन्थाः एवञ्च तदनन्तरम् अलङ्कारशास्त्रस्य इतिहासः इति तेलुगु भाषया अलङ्कारशास्त्र इतिहासं लिखितं। तदनन्तरं कोवैरसः इति नाम्ना अन्यः एकः ग्रन्थः साहित्यशास्त्रसम्बन्धी ग्रन्थः रचितः अस्ति। एवं तान् उद्दिश्य 2-3 निमेषेषु किमपि वक्तुं न शक्नुमः वयं। सर्वे अत्र ये उपस्थिताः वर्तन्ते गुरुवर्याणां विषये सर्वेपि जानन्त्येव। अतः इदानीम् अहम् अत्र अस्ति अस्माकं विशिष्टातिथिरूपेण अत्र सम्प्राप्तः नारुमञ्चि अनन्तकृष्णमहोदयाः, प्रसिद्धाः हैदराबाद नगरे हैकोर्ट मध्ये प्रसिद्ध न्यायकोविदाः एते, संस्कृतसेवकाः, निरन्तरं संस्कृतसेवकाः। तेभ्यः स्वागतं व्याहरामि। एवञ्च अस्माकं प्रार्थनाम् अङ्गीकृत्य अत्र आगताः आदौ एव उक्तवान् जड्डीपाल् महाशयाः यथा सुब्रह्मण्येन उक्तं विविधशास्त्रेषु निष्णाताः एते अद्य अस्माकं प्रार्थनाम् अङ्गीकृत्य अस्मान् उद्बोधयितुम् आगताः इति महान् सन्तोषः। एवञ्च अन्यः विशेषः अस्ति, अत्र निरन्तर संस्कृत भारती समुपासकाः जम्मूकृष्णशास्त्रिवर्याः अत्र आगताः। तेभ्यः हार्दिकं स्वागतं व्याहरामि। महान्तं सन्तोषम् अनुभवामः वयं भवन्तं दृष्ट्वा अत्र भवद्भ्यः स्वागतं व्याहरामि। एवञ्च अनेके मित्राणि विद्वांसः अस्माकं विद्यार्थिनः अनेके अत्र सम्प्राप्ताः सर्वेभ्यः पुनः एकवारं स्वागतं व्याहृत्य आचार्यान् जड्डीपाल महाशयान् अनुरुन्धे इदानीं स्वभाषणेन अस्मान् अनुग्रहीतुम्। श्रूयते महोदय? अतुलित बलधामन् हेमशैलाभदेहं धनुजवनकृशानुं ज्ञानिनामग्रगण्यं
सकल गुण निधानं वानराणामधीशं रघुपति प्रिय भक्तं वादजातं नमामि। बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनूमत् स्मरणात् भवेत्। आचार्याणां पद्मश्री बिरुदांकितानां आचार्य पुल्लेल श्रीरामचंद्रडु महाशयानां पुण्यतिथिम् अभिलक्ष्य एषा व्याख्यान परंपरा अत्र समायोजिता इति सर्वप्रथमं संस्कृत परिषदः निदेशक महाशयान् अन्यांश्च कार्यकर्तॄन् अत्र उपस्थितान् सर्वानपि विदुषः संस्कृत समुपासकान् संस्कृत सरस्वती समाराधकांश्च भवतः सर्वान् भवतीश्च सर्वाः अहं सर्वप्रथमम् आदौ अभिनन्दामि। गीर्वाणवाण्याः समाराधकाः भवन्तः भवत्यश्च अद्य सोमवासरे अपि इदानीं बद्धश्रद्धाः शृण्वन्तः सन्ति श्रोष्यन्ति च इति अहं विश्वसिमि। अस्माकं सर्वेषामपि ज्येष्ठाः मार्गदर्शकाः चमूकृष्ण शास्त्री महाशयाः वरिष्ठाः संस्कृत सेवा परायणाः अपि अत्र समायाताः। तेषां समेषां मम हार्दाः महान् गभीरश्च अष्टाशीति वर्षाणि निरुह्य शिष्यान् प्रशिष्यान् निर्माय तांश्च सर्वान् अत्युन्नते पदे समायोज्य तेषां योग्यताः सर्वाः अपि दृष्ट्वा तेषां योग्यानि स्थानानि कल्पयित्वा संस्कृत वाण्याः समाराधनम् इदानीमपि ते पुल्लेल श्रीरामचंद्र महाशयाः कुर्वन्ति इति सर्वे भावयितुं शक्नुवन्ति। पाठनं कुर्मः किन्तु वयं योग्यान् चेतुम् असमर्थाः भवामः। किन्तु अस्माकम् आचार्याः पुल्लेल श्रीरामचंद्र महाशयाः नाना विश्वविद्यालयेषु नाना संस्थानेषु अध्यापक पदानां कृते उपाचार्य पदानां कृते आचार्य प्रोफेसर पदानां कृते याश्च समितयः भवन्ति स्म तासु प्रायशः सर्वासु समितिषु पुल्लेल श्रीरामचंद्र महाशयाः अवश्यं सर्वत्र आसन् इति बहुत्र वयं सर्वेपि दृष्टवन्तः अनुभूतवन्तश्च। न केवलमिदं तेषां प्रश्नकरणस्य यः पटिमा तेषां प्रश्नकरणस्य गांभीर्यं तलस्पर्शित्वं तत्सर्वं तेषां शिष्यैः प्रशिष्यैः एवञ्च तेषां वाण्याः प्रकांड पांडित्यं श्रुत्वा हृत मनसा मयापि एतत् सर्वं बहुत्र स्थानेषु सम्यक् अवलोकितमस्ति। यद्यपि अहं तेषां साक्षात् शिष्यः न, किन्तु 20 तेषां व्याख्यानानि मया नाना विश्वविद्यालयेषु श्रुतानि। तथैव तिसृषु समितिषु चयन समितिषु
ये तत्र विशेषज्ञाः आसन् तत्र अहं स्वात्मानं व्याख्यातरूपेण तत्र चयनार्थम् अहम् उपस्थापितवान्। अतः अहम् एतत् जानामि, तेषां पाण्डित्यं, प्रश्नस्य सूक्ष्मतां, प्रश्नस्य प्रश्नानां गरिमाणञ्च अहं जानामि। सामान्यतया मया इदानीं भवतां पुरस्तात् केवलं बीटिंग अराउंड द बुश इति उच्यते, अर्थात तेषां पाण्डित्यस्य प्रकर्षः सामान्येन मया उद्घाटयितुम् अशक्यः एव, किन्तु केचन तादृशाः विषयाः संस्कृतज्ञं कमपि अस्मिन् काले अवाङ् मनस गोचरं करोति, तादृशाः केचन प्रश्नाः सन्ति, विषयाः सन्ति, तान् अहं भवतां पुरस्तात् उपस्थापयितुं शक्नोमि। आचार्य पुल्लेल श्रीरामचन्द्रुडु महाशयाः मैलापुर संस्कृत कॉलेज इति तस्मिन् काले प्रसिद्धे मद्रास संस्कृत कलाशालायाम् अद्वैत वेदान्ते गृहीत विद्याः, शास्त्री चरणानां पार्श्वे गृहीत विद्यां तत्र परिसमाप्य ते सर्वप्रथमं हिंदी भाषायाः अध्यापकत्वेन कार्यम् अलभत। ततः परम् अध्ययनस्य जिज्ञासा जागृता इति, विशिष्टाध्ययनस्य जिज्ञासा जागृता इति ते काशी हिंदू विश्वविद्यालयम् अगच्छन्। पश्यन्तु, विद्यासु, विद्यायाः साधने, विद्यायाः समाराधने तेषां प्रेम। तत्र गत्वा तैः व्याकरणं साहित्यं च पुनः अधीतम्। तत्र काशी हिंदू विश्वविद्यालयस्य आर्ट्स फैकल्टी मध्ये तत्रैव तैः आंग्ल भाषायाम् अपि एमए उपाधिः प्राप्तः। तत्रैव काशी हिंदू विश्वविद्यालये हिंदी भाषायाम् अपि उपाधिः प्राप्तः। एतदस्माभिः ज्ञेयम्, एकः आचार्यः, एकः अध्येता तस्मिन् काले 53 इति मन्ये, 1953 तः आरभ्य 56 पर्यन्तं तैः महती साधना काश्यां निहिता इति तेषां विद्यायाः सिद्धिः। ततः परं ते ओस्मानिया विश्वविद्यालये संस्कृत विभागे आचार्यत्वम्, अर्थात आचार्यः लेक्चरर पदे ते प्रतिष्ठापिताः। किन्तु तेषाम् अध्ययनाध्यापने या रुचिः, संशोधने या रुचिः, संशोधनम् अग्रे नेयम् इति यच्चिन्तनं, तच्चिन्तनम् आधारभूतमसीत्। सेमिनल थॉट इति उच्यते, मूलभूतं चिन्तनं। तैः कंट्रीब्यूशन ऑफ पंडित राजा to Sahitya Shastra, Pandita Raja's contribution through Rasagangadhara to Sahitya Shastra इति विषयः स्वीकृतः। इदानीं यदि तैः सह विषयः स्वीक्रियते केनचित् पंडितराजस्य साहित्यशास्त्रं प्रति अवदानं, योगदानं, चिन्तनमिति, इदानीं तु आश्चर्यकरं नास्ति। किन्तु यस्मिन् समये तैः तत् चिन्तनं विहितं, तस्मिन् काले रसगंगाधरस्य निर्णयसागर मुद्रणं, निर्णयसागरस्य कश्चन भागः, 15 पृष्ठात्मकः कश्चन भागः एव तत्र उपलब्धः आसीत्। ततः परं काशीतः प्रथमः भागः एव मुद्रितः आसीत्। ततः तैः नाना प्रदेशान् अटित्वा तस्य ग्रन्थस्य शोधार्थम् आधारभूतः कश्चन ग्रंथः तैः निर्मितः। अर्थात् रसगंगाधरस्य रीडेबल कॉपी इति उच्यते, अध्ययनार्थं मूलभूता सामग्री तैः निर्मिता।
इदं तु तैः साक्षात् मम कृते उक्तमासीत्। अहं तु कदाचित् तान् पृष्टवान् भवतां शोधार्थं रसगंगाधरस्य का वा प्रतिकृतिः भवद्भिः आश्रिता इति। तदानीं तैः एकम् उत्तरं दत्तम्, अर्थात् तेलुगु भाषायां तैः उक्तमिदं, చూడు ఇప్పుడేదో ఎన్నో పుస్తకాలు ఉంటాయి, ఆ సమయంలో మాకు లైబ్రరీ ఉండేదే కాదు, ఎక్కడనో వెళ్ళి ఆ తాళపత్రాలు వెతికి మనము అన్ని రాసుకొని వచ్చి గురుగారికి చూపెట్టేవారు అని చెప్పారు. అర్థాత్ తదానీం గ్రంథాః ఈదృశాః సులభాః నాసన్, ఇతస్తతః గ్రంథాన్ అన్విష్య సంశోధనార్థం ఆధారభూత సామగ్రి స్వయం నిర్మాయ तस्य उपरि सामग्र्याः उपरि तस्याः सामग्र्याः आश्रयेण शोधप्रबन्धाः निर्मेयाः आसन् इति तेषां चिन्तनमासीत्। इदं चिन्तनं तु अधुना काले, अधुनातने काले अनुसन्धानाय आधारभूतं चिन्तनमस्ति। किमर्थम् अहं कथयामि, अस्मिन् काले संस्कृतशास्त्रेषु अनुसन्धातारः सन्ति। ते सामान्यतया मुद्रितान् ग्रन्थान् स्वीकृत्य तत्र तौलनिकम् अध्ययनं, तौलनिकं चिन्तनं, समीक्षात्मकम् अध्ययनं कुर्वन्ति। किन्तु मूलभूता या सामग्री तस्य पुस्तकस्य विषये अस्ति ग्रन्थालयेषु इदानीमपि सहस्रशः ताललिपिग्रन्थाः ग्रन्थालयेषु सन्ति। तान् ग्रन्थान् न कोऽपि पश्यति, अर्थात् करस्पर्शं विना ते तालपत्रग्रन्थाः, ताः पाण्डुलिपयः ग्रन्थालयेषु एव स्वयं विच्छिन्नाः भवन्ति। यदि अनुसन्धातारः तालपत्राणि न पश्यन्ति तर्हि तासां पाण्डुलिपीनां जागरयिता कः अस्ति, स्पर्शकः कः अस्ति, ते तासां ताललिपीनाम् उद्घाटकः कः अस्ति। वर्षाणि यावत् बह्वीनां ताललिपीनाम् उद्घाटक, तालग्रन्थानां तालपत्राणाम् उद्घाटकः एव न भवति। तैः इदं तदानीं काले उक्तमासीत्, न हि एवं न करणीयं, प्रत्येकम् अपि शोधच्छात्रः तालपत्रग्रन्थालयं गत्वा मूलग्रन्थं यथा कथञ्चित् पश्येत्, तत्र विद्यमानम् अंशं यदि किञ्चित् नवीनमस्ति अथवा किमपि च्युतमस्ति, त्यक्तमस्ति, तत्सर्वम् अवलोकयेत् इति उक्तमस्ति। अन्यमपि कमपि विषयं स्मरामि, तैः साक्षात् मम कृते उक्तमस्ति। वक्रोक्तिजीवितम् इति ग्रन्थः तेलुगु भाषायाम् अपि तैः अनूदितः एषः ग्रन्थः। वक्रोक्तिजीवितमु इति नाम्ना तैः अनूदितः। तदुपरि अपि बालबोधिनी व्याख्या प्रसिद्धा अस्ति तेषां। बालबोधिनी नाम्ना 80 व्याख्याः तैः समारचिताः, मनोहरया वाण्या, अतीव सुबोध्यया भाषया, सुबोध्यया तेलुगु भाषया इति अतएव कथयामि। यत्र मम कृते सन्देहः आसीत् ते सर्वेपि सन्देहाः सुबोधां तेलुगु भाषाम् अधीत्य अहं दूरीकृतवान् ताः संशीतिः। अतएव कथयामि, सुबोध्या भाषा, तत्र एकः ग्रन्थः बालबोधिनी व्याख्या सहितः वक्रोक्तिजीवितम् इति। तत्र वक्रोक्तिजीवितम् आश्रित्य तैः इदम् उक्तमस्ति। वक्रोक्तिजीवितस्य आधारभूता प्रतिकृतिः एतावत्पर्यन्तं प्रतिकृतिद्वयी एव विराजते। अर्थात एका प्रतिकृतिः राधेश्याम मिश्रस्य चौखम्बा द्वारा प्रकाशिता, ततः परं एस.के. डे महाशयेन कलकत्ता विश्वविद्यालयात् प्रकाशिता। इदं द्वयं तु अत्यन्तं प्रसिद्धं। तैः आचार्यैः पुलेल श्रीरामचन्द्रुडु महाशयैः तेलुगु भाषायाम् आधारभूतस्य यस्य ग्रन्थस्य वक्रोक्तिजीवितस्य अनुवादः कृतः, तस्य ग्रन्थस्य आधारः अस्ति कर्णाटक विश्वविद्यालयस्य संस्कृत विभागेन, कर्णाटक संस्कृत विश्वविद्यालयः नास्ति, कर्णाटक विश्वविद्यालयः धारवाडस्थः। तत्र आचार्याः के कृष्णमूर्ति महाशयः आसन्। तेषां सम्पादकत्वे
वक्रोक्त जीवितस्य चतुरुन्मेष सहितस्य प्रकाशनं कृतमस्ति। तस्य प्रकाशनस्य आधारेण आचार्यैः पुल्लेल श्रीरामचन्द्रो महाशयैः तेलुगु भाषायां बालबोधिनी सहितं वक्रोक्त जीवितम् इति ग्रन्थः अनूदितः। अर्थात दक्षिण भारतीय भाषासु अर्थात कन्नड भाषायामपि कृष्णमूर्ति महाशयैः अनुवादः कृतः बहूनां काव्यशास्त्रीय ग्रन्थानां, किन्तु पुल्लेल श्रीरामचन्द्रो महाशयाः अशीत्यधिकान् साहित्यशास्त्र ग्रन्थान् प्रायशः सर्वान् इति कथयामि तेलुगु भाषायाम् एतेषां सर्वेषां साहित्यशास्त्रीय ग्रन्थानाम् अनुवादं कृत्वा सरस्वत्याः ईदृशं भाण्डारं समवर्धयन्। कारणमस्ति, यदि प्रादेशिक भाषायां संस्कृतस्य ईदृशम् अत्युच्चं चिन्तनं यदि न भविष्यत् तर्हि चिन्तन संपदः समभिवर्धनमपि न भविष्यत्। अर्थात वक्रोक्त जीवितस्य पुनः प्रतिद्वन्द्वि सिद्धान्तः, पुनः अनुमान सिद्धान्तः, इमे सर्वेपि सिद्धान्ताः आंचलिक भाषासु रीजनल लैंग्वेजेस अर्थात अस्माकं राष्ट्रीय भाषाः याः याः सन्ति तासु भाषासु यदि ईदृशः अनुवादः न भवति तर्हि ईदृशं चिन्तनमपि न गच्छति। अतः तैः आचार्यैः पुल्लेल श्रीरामचन्द्रो महाशयैः संस्कृत साहित्य शास्त्रे देववाण्याम् अस्माकं प्राचीनैः आचार्यैः निर्मिताः ये ग्रन्थाः काव्यादर्शः भवतु, काव्यालङ्कारः भवतु, भामहालङ्कारः भवतु, वक्रोक्ति जीवितं भवतु, रसगङ्गाधरः भवतु, ध्वन्यालोकः भवतु, अनुमान सिद्धान्तः, ध्वनेः खण्डनमपि भवतु, इमे सर्वेपि सिद्धान्ताः अस्माकं प्रादेशिक भाषासु तत्र तत्र चिन्तनम् अनुसृत्य तैः ते पक्षाः सम्यक् भाषाद्वारा उद्घाटिताः। अन्यदपि अत्र चिन्तनस्य स्रोतः अस्ति। कारणम् अस्मिन् वर्षे राष्ट्रीय संस्कृत विश्वविद्यालये तिरुपतौ आचार्यैः मुरलीधर शर्मा महाशयैः संस्कृत विश्वविद्यालये सर्वप्रथमम् अनुवाद विभागः स्थापितः, ट्रांसलेशन डिपार्टमेंट। पुल्लेल श्रीरामचन्द्रो महाशयाः 2000तमे वर्षे अपि अस्माकं राष्ट्रीय संस्कृत विद्यापीठे यस्मात् विद्यापीठात् अहं सेवां करोमि यस्मिन् विद्यापीठे मूलतः तत्र विद्यापीठे कार्यपरिषदः सदस्याः आसन्, शिक्षा विद्वत् परिषदः सदस्याः आसन्। एकवारं तैः उक्तमासीत् संस्कृत विश्वविद्यालयेषु अनुवाद विभागाः भवेयुः, अनुवाद विभागाः तादृशाः भवेयुः ये अनुवाद विभागाः अन्य भाषा ग्रन्थान् संस्कृते अनूद्य प्रथमं स्थापयेत्। अस्माकं विश्वविद्यालये तादृशाः ग्रन्थाः पाठिताः भवेयुः ये अन्यत्र विश्वविद्यालये आधुनिकीभ्यः भाषाभ्यः पाठ्यन्ते। अर्थात् अनुवादस्य सिद्धान्तः, भाषानुवादः, भावानुवादः, शब्दानुवादः, वाक्यानुवादः, अर्थात् ईदृशाः सैद्धान्तिक पक्षाः। तथैव सैद्धान्तिक पक्षाणाम् अन्वयनं, कार्यान्वयनं, एप्लिकेशन् अस्माभिः कथं वा करणीयं संस्कृत विषये इति चिन्तनम् अस्माकं संस्कृत विश्वविद्यालये भवेत् इति आचार्यैः उक्तम्। ते एतत् कार्यं न केवलं वाचा उक्तवन्तः, तैः इदं सर्वं कृत्वा दर्शितमस्ति। तत्र एकम् उदाहरणम् अहं दास्यामि। वयं चिन्तयामः पाश्चात्य दर्शनानि अत्यन्तं कठिनानि सन्ति, दुर्बोध्यानि सन्ति, अवबोद्धुम् अशक्यानि सन्ति, कठिनानि सन्ति, तत्र अवगमनम् एव क्लेशाय नास्ति, अवगमनम् एव सुलभं नास्ति इति कथयन्ति। अस्माकम् आचार्याः पुल्लेल श्रीरामचन्द्रो महाशयाः
पाश्चात्य दर्शन सिद्धांत आश्रयेण पाश्चात्य दर्शनानां संग्रह रूपेण एकं ग्रंथं रचितवन्तः। अर्थात् सः ग्रन्थः न केवलम् अनुवादः साररूपः अस्ति। ये दर्शनं स्वीकृत्य विशेषतः पाश्चात्य दर्शनं स्वीकृत्य यूपीएससी संघ लोकसेवा आयोगस्य सेवाम् IAS IPS इत्यादि सेवाः कृते परीक्षां लिखन्ति, सेवाः प्राप्तुं परीक्षां लिखन्ति, तेषाम् आनुकूल्यं भवतु इति धिया तैः संस्कृतमाध्यमेन पाश्चात्य दर्शनानि आश्रित्य ग्रन्थाः लिखिताः। इदमपि तेषां किमुच्यते ग्राउंड ब्रेकिंग कंट्रीब्यूशन, अर्थात ईदृशं चिंतनम् ईदृशं तेषां चिंतनम् अस्ति, तस्य स्मरणं तेषां पुण्यतिथौ अस्माभिः अद्य क्रियते। गीतांजलिः इति रवीन्द्रनाथ ठागोरस्य विश्व प्रसिद्धः पुरस्कृतः कविता संग्रहः। तादृशस्य संग्रहस्य संस्कृतेन तैः अनुवादः कृतः। तेषाम् अत्यन्तं बाल्ये वयसि तैः कृतः। तैः इदं मम कृते उक्तमासीत्, अहं तु अनुवादं कथं करोमि इति ईदृशं कार्यं करोमि। अर्थात् एकं पद्यं स्वीकरोमि, पद्यस्य संस्कृतेन अनुवादं करोमि, तस्य यदा यदा गच्छामि तदानीम् अन्यान् प्रति प्रदर्शयामि, पुनः मम तत्र अभिरुचिः वर्धते इति तैः उक्तमासीत्। अर्थात् आचार्यात् पादमादत्ते पादं शिष्यस्वमेधया पादं सब्रह्मचारिभ्यः पादं कालक्रमेण च इति 80 वयसि, अर्थात् 2000 मध्ये तेषां वयः 75 आसीत्। तस्मिन् समये तैः एतद् मम कृते साक्षात् उक्तमासीत्। अर्थात् आचार्याणां सौहार्दः अर्थात् वात्सल्यं मयि आसीत्। अतः तदहम् इदानीं सप्रश्रयं सश्रद्धं तदहं स्मरामि। अन्यदस्ति आंग्लेयां किंचित् पदमस्ति मल्टी फेसेटेड पर्सनालिटी, अर्थात बहुमुखी व्यक्तित्वं। न केवलं हिंदी भाषा, न केवलं आंग्ल भाषा, न केवलं संस्कृत भाषा, ते तमिळ भाषामपि तथैव कथयन्ति स्म यथा ते तेलुगु भाषां। आंग्ल भाषायामपि तेषां तथैव सामर्थ्यम् आसीत् यथा संस्कृते तेषां सामर्थ्यं दृष्टम्। राष्ट्रीय संस्कृत संस्थानेन एकः ग्रन्थः प्रकाशितः, यत्र मया तैः आचार्यैः सह मिलित्वा तत्र कार्यम् अर्थात् तस्य संपादने कार्यं विहितमासीत् 1997 वर्षे। द इगालिटेरियन एंड पीस सीकिंग ट्रैट ऑफ इंडियन माइंड, अर्थात् सर्व समभावस्य शांति संकेतस्य विषये सः ग्रन्थः। अर्थात् अस्माकं शास्त्रेषु, अस्माकं वेदेषु, अस्माकं सुभाषितेषु, अस्माकं काव्येषु सर्व समभाव विषये, शांति प्रचार विषये ओम शांति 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 इति वेद मंत्र द्वारा सर्वत्र अर्थात भूम्याम आध्यात्मिकी शांति, आधिदैविकी शांति, आधिदैविकी शांति, आधिभौतिकी शांति सर्वत्र प्रसरतु इति यत् चिन्तनम् अस्ति, तत् चिन्तनम् आश्रित्य तैः द इगालिटेरियन एंड पीस सीकिंग ट्रैट ऑफ इंडियन माइंड इति आंग्लेयां कश्चन ग्रन्थः, अनुपमः ग्रन्थः तैः निर्मितः। सर्वेभ्यः नाना ग्रन्थेभ्यः उद्धरणानि संगृह्य तत्र अहम् एतद् अपश्यम् अनुसन्धानस्य प्रविधिः प्राचीनैः आचार्यैः कथम् आश्रियते। तस्मिन्नपि वयसि तैः किं कृतमासीत्, सर्वत्र नाना ग्रन्थेभ्यः सुभाषितेभ्यः महाभारतात् रामायणात् पंक्तिः संगृह्य कार्ड मध्ये विलिख्य तदाश्रित्य तैः एकः ग्रन्थः माकिं 20,000 पुटानि तत्र ग्रन्थे, किन्तु सच ग्रन्थः अत्यमूल्य ग्रन्थः। अहम् आमूलचूलं तस्य ग्रन्थस्य अध्ययनम् अकरवम्। अनन्तरं तत्र तैः महान् उपदेशः अपि प्रदत्तः आसीत्। अर्थात् संस्कृते विद्यमानानां दृशानां चिन्तनानां प्रस्तुतीकरणे अस्माभिः कथं भाव्यं, समाजाय अस्माभिः संस्कृतस्य सारः अस्माकं समाजस्य, अस्माकं मानव संघस्य सर्व उद्धाराय, अर्थात सर्वे एकीभूत मनस्काः भवेयुः, सर्वे शास्त्रेभ्यः वेदेभ्यः अस्माकं चिन्तन स्रोतोभ्यः वयं किं कुर्मः, किं स्वीकुर्मः, समाजाय किं
प्रस्तुमः इति तैः तत्र ग्रन्थे सम्यक् प्रदत्तमस्ति। उदाहरणम् एकं कथयामि तस्मादेव ग्रन्थः, यतः इदानीं तदहं स्मरामि। तत्र तैः चिन्तनं प्रदत्तमस्ति, धर्मार्थ काम मोक्षाः इति चत्वारः पुरुषार्थाः। अस्माभिः चिन्त्यते पुरुषार्थचिन्तनं नाम अत्यन्तं प्राचीनं चिन्तनम्। एवं चेत् अस्मिन् काले वेदान्तचिन्तनं विहाय अस्माभिः यदि धर्म अर्थ चिन्तनम् इदं द्वयमेव अस्माभिः करणीयमस्ति, ततः अग्रे यदस्ति अर्थात् मोक्षचिन्तनमस्ति तत्सर्वम् अस्माकं कृते कदाचित् आवश्यकमेव नास्ति इति अत्यन्तं लौकिकाः चिन्तयन्ति। तर्हि तस्मिन् ग्रन्थे अस्माकं शास्त्रेषु प्रत्येकं जनस्य उपयोगाय पुरुषार्थानां चतुर्णामपि पुरुषार्थानां चिन्तनं कथम् आवश्यकम् इति तैः सूक्ष्मतया प्रस्तुतम्। अर्थात् शास्त्रे विद्यमानाः पङ्क्तयः कॉन्टेम्पररी प्रॉब्लम अर्थात समकालिक समस्यानां निवारणार्थम् अस्माभिः कथं चिन्तनीयाः, समस्या परिहाराय पङ्क्तयः कथम् अस्माभिः व्याख्येयाः इति तैः तत्र स्पष्टं दर्शितमस्ति। उदाहरणं कथयामि। भद्रं कर्णेभ्यः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः इति प्रसिद्धः मन्त्रः। तत्र डायलॉग इति उच्यते, डायलॉग कंटेम्पररी डायलॉग इति अस्माभिः उच्यते। अमर्त्य सेन महाशयेन कश्चन ग्रन्थः अपि तत्र उल्लिखितः अस्ति, आर्ग्युमेंटेटिव इंडियन इति अत्यन्तं प्रसिद्धः ग्रन्थः, परवर्ती काले रचितः अस्ति। तत्रापि ईदृशाः रेफरेन्स् सन्ति। किन्तु भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः इति मंत्रस्य पंक्तिद्वयं तत्र तैः आचार्यैः अस्य इंटरप्रिटेशन विषये उक्तमस्ति। अर्थात् वयं कथं समाजं पश्यामः, समाजात् वयं किं शृणुमः, किं श्रुत्वा वयं एतस्य पंक्तिविशेषस्य अर्थं समाजाय व्याख्यास्यामः। एतस्य विषये किं सेमिनल थॉट इति उच्यते, आधारभूतं चिन्तनम् उक्तमस्ति। भद्रं श्वश्रेयसं शिवं भद्रं कल्याणं मंगलं शुभम। अर्थात समाजाय यत् शुभं चिन्तनमस्ति, समाजाय उपयोगी यत् चिन्तनमस्ति तत्सर्वं वयं मधुमक्षिका इव संगृह्य पुष्पेभ्य यथा मधु संगृह्य एकत्र प्रददाति मधुमक्षिका, मधुच्छत्रे संग्रहं करोति, तथैव वयमपि शास्त्रेभ्यः एतत् संगृह्य समाजाय दद्मः इति रहस्यं भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः इति मन्त्रे तस्य रहस्यं योजितमस्ति आचार्यैः उक्तमासीत्। यदा अहं तैः सह सम्भाषणं करोमि स्म, ईदृशस्य मन्त्रस्य अस्मिन् ग्रन्थे योजनेन किं प्रयोजनम् इत्यपि कदाचित् मम चिन्तनम् आसीत्। एवमेव शतशः उद्धरणानि तैः तस्मिन् ग्रन्थे संगृहीतानि सन्ति, यस्य ग्रन्थस्य इदानीमपि रिलेवेन्स् अस्ति। ईदृशस्य ग्रन्थस्य नाना भाषासु अनुवादः भवेत्, तत्र जनं प्रति एतस्य ग्रन्थस्य वयं प्रसारं कुर्मः, तदानीं संस्कृते वेदे च विद्यमानस्य रहस्यस्य उद्घाटनं भवितुमर्हति। पुनः आगच्छामः तेषाम् अत्यन्तं प्रियं शास्त्रं साहित्यं। तैः भारतस्य प्राचीनतमे विश्वविद्यालये अर्थात् सम्पूर्णानंद संस्कृत विश्वविद्यालयः इति अत्यन्तं प्राचीनः विश्वविद्यालयः, तत्र साहित्यमाश्रित्य एकं व्याख्यानं रसगंगाधरस्य रसचिन्तनं, रसगंगाधरे रसचिन्तनम् इति तेषां व्याख्यानम् अहं साक्षात् श्रुतवान्। तदाश्रित्य मया किञ्चित् वक्तव्यमस्ति। तस्यैव ग्रन्थस्य प्रकाशितरूपः अस्ति को वै रसः इति चिन्तनमासीत्। अत्रैव उपस्थापनमस्ति को वै रसः। रसः कः? इदं शास्त्रीयं चिन्तनम्, इदं शास्त्रीयं चिन्तनं। तैः को वै रसः इत्यत्र अन्तिमे तैः ब्रह्मसूत्रस्य
आनंदाधिकरणे यद् रहस्यं दृश्यते तेन रहस्य चिंतनेन सह पंडितराजः साहित्यशास्त्रीयं रसचिंतनं समायोजयत् इति कश्चन सिद्धान्तः तैः उपस्थापितः। को वै रसः इति ग्रन्थे, अर्थात् रसं ह्येवायं लब्ध्वा आनंदी भवति इति उपनिषत् पंक्तिः तैः साहित्यशास्त्रे सम्यक्तया तस्मिन् ग्रन्थे रसो वै सः इति ग्रन्थे सम्यक्तया तत्र सा पंक्तिः विवृता। तत्र कश्चन अन्यः विषयः अस्ति। उत्तरदेशे साहित्यशास्त्रचिन्तने आचार्य रेवाप्रसाद द्विवेदी महाशयानाम् एकः पक्षः अलङ्काराः एव काव्ये प्रधानाः इति तेषां पक्षः। तत्र ध्वनिः प्रधानः नास्ति तेषां पक्ष। इदानीं तु ते आचार्याः न सन्ति अस्माकं मध्ये। रेवाप्रसाद द्विवेदी महाशयाः अचिरादेव ते दिवङ्गताः। तैः काव्यालङ्कारकारिका इति कश्चन अनुपमः ग्रन्थः निर्मितः रेवाप्रसाद द्विवेदी महाशयैः। तत्र ग्रन्थे तैः एषः सिद्धान्तः उपस्थापितः, काव्ये अलङ्काराः एव प्रधानाः, अलङ्काराणां ग्रथने एव कवेः प्रतिभायाः प्रसूतिः भवति, ध्वनिः न कश्चन। ते ध्वनिविरोधवादिनः। तत्र निबन्धे रसो वै सः इति निबन्धे काश्यां तैः तेषस्य खण्डनं विहितम्। अर्थात् पंडितानां विचारचातुरी अनन्या एव भवति। अनुपमा एव विचारवैखरी, तादृशी विचारवैखरी मया तत्र श्रुता। साक्षादेव सा वैखरी मया तत्र श्रुता सम्पूर्णानंद संस्कृत विश्वविद्यालये। इदम् अतएव कथयामि। इदानीमपि उत्तरदेशे यदि दक्षिणदेशात् कश्चित् साहित्यशास्त्रज्ञः गच्छति तदानीं ते पृच्छन्ति किं भवद्भिः पुलेल श्रीरामचन्द्र महाशयाः ज्ञायन्ते वा इति। अर्थात् साहित्यशास्त्रस्य दक्षिणदेशे कश्चन अध्येता विद्वान् प्रतिमानं तस्य स्टैंडर्ड नाम पुलेल श्रीरामचन्द्र महाशयः। इदानीमपि वाराणस्यां दिल्ल्यां भारतस्य प्रसिद्ध विश्वविद्यालयेषु ते समितौ आसन्। एवमेव आचार्य रेवाप्रसाद द्विवेदी सदृशाः ये अत्यन्तं वरिष्ठाः विद्वांसः साहित्यशास्त्रे अन्येषु शास्त्रेषु च तत्र ते सर्वेपि आचार्याः पुलेल श्रीरामचन्द्र महाशयानां विषये, तेषां वैदुष्य विषये, तेषां पाण्डित्य प्रकर्ष विषये ते कृतपरिचयाः, प्राप्तपरिचयाः, तेषां चिन्तनघाटी परिचयवन्तः एव आसन्। तेषां विषये अत्यन्तं गौरवम् आदरश्च तेषाम् आसीत्। ईदृशाः आचार्याः न केवलं किं शास्त्रग्रन्थ ग्रन्थि जटिलाः, ते रसीकृतमानसाः, रामायणादि काव्य परिपाके निमज्जन दक्षाः। अतएव तैः सप्त संपुटात्मकः वाल्मीकि रामायणम् इति वाल्मीकि रामायणस्य साराविष्कारकः ग्रन्थः तैः निर्मितः। वाल्मीकि रामायणस्य प्रत्येकम् अपि श्लोकः प्रत्येकं पद्यम् अपि तैः साररूपेण तात्पर्य प्रकाशक रूपेण तैः तत्र सप्त संपुटात्मके ग्रन्थे प्रकाशितम्। एवमेव तैः कश्चन सुभाषित संग्रहात्मकः अपि ग्रन्थः तैः निर्मितः। नाना ग्रन्थेभ्यः सुभाषितानि संगृहीतानि, सुभाषितानां सारः अपि संगृहीतः। एवमेव तैः साक्षात् कश्चन ग्रन्थः दत्तः आसीत्। सूर्यं प्रति भास्करं प्रति आरोग्यं भास्करादिच्छेत् इति सूर्य प्रार्थनात्मकः कश्चन ग्रन्थः तैः संगृह्य तत्र सूर्य प्रार्थनाम् आश्रित्य नाना स्तोत्राणि संगृहीतानि। इदम् अतएव उच्यते
ये केचन पंडिताः भवन्ति महान्तम् अत्यन्तम् उद्ग्रन्थमेव पश्यन्ति, किन्तु पुल्लेल श्रीरामचन्द्र महाशयाः इदं जानन् समाजः किम् इच्छति संस्कृतज्ञः। समाजः इच्छति स्तोत्रम् इच्छति, समाजे यस्य उपयोगः साक्षादस्ति तं ग्रन्थम् इच्छति। उदाहरणम् इदम् अहम् असकृत् कथयामि। समाजः ज्योतिषम् इच्छति, समाजः पुराणमिच्छति, समाजः स्मृति तात्पर्यम् इच्छति। किन्तु अस्माकं विद्या व्यवस्था, संस्कृत विद्या व्यवस्था अस्मिन् काले इदं सर्वमपि दूरे स्थापयति। अर्थात विश्व आगताः, इदानीम् आगताः। श्रावयन्तु। महोदय श्रूयते? इदानीं श्रूयते, श्रूयते। मध्ये व्यत्ययः सञ्जातः, क्षमां याचे। तथा नैव वक्तव्यम्। आचार्यैः पुल्लेल श्रीरामचन्द्र महाशयैः संस्कृतस्य विज्ञानस्य सम्बन्धं प्रचारयितुं राष्ट्रीय संस्कृत संस्थान संस्कृत विज्ञान चिन्तनस्य प्रसाराय ईदृशः ग्रन्थः निर्माय प्रकाशितः। आचार्याः नाम इत्थं स्थापितवन्तः, वैज्ञानिक शाण्डिल्यं तादृशस्य ग्रन्थस्य। तस्मिन् ग्रन्थे पाणिनेः सूत्र संस्कृत व्याकरणस्य का वा विज्ञान परंपरा, न्याय
न श्रूयते भोः। आन्लैन् व्यवस्थायाः डिस्टर्बेन्स् अस्ति, इदानीम् आगच्छन्ति पुनः। आगताः, इदानीम् आगताः। तस्मिन् ग्रन्थे पाणिनेः न्यायवैशेषिक शास्त्रस्य च विज्ञानचिन्तनं कीदृशम् इति तैः वैज्ञानिक षाण्मुखम् इति लघुग्रन्थे अत्यन्तं विशदतया एतत् संस्कृतमाध्यमेन प्रस्तुतमस्ति। वयम् अग्रे गच्छामः, इतोपि चिन्तनीयाः विषयाः सन्ति। तेषाम् एकः अति लघुग्रन्थः अस्ति कौण्डिन्यस्मृतिः। बहुत्र प्रचारः न जातः एतस्य, किन्तु कौण्डिन्यस्मृतिम् अधिकृत्य प्रकाशनानि न सन्त्येव। अत्र सर्वप्रथमम् आचार्यैः एव कौण्डिन्यस्मृतेः बहुत्र अश्रुतस्य एतस्य अति महार्घस्य ग्रन्थस्य तैः प्रकाशनं विहितमस्ति। अन्यदेकमस्ति स्मृति शङ्खलिखितस्मृतेः, तेषाम् एकं प्रकाशनमस्ति। शङ्खलिखितस्मृतेः तेषाम् अत्यन्तं प्रकाशनम्, अर्थात् इमानि सर्वाण्यपि पुस्तकानि तादृशानि सन्ति यैः विशेषतः दक्षिणभारते अन्येन एतत् चिन्तनं पूर्वं न कृतमेव अस्ति। अन्यैः एतादृशम् उपस्थापनं पूर्वं न कृतमस्ति। महाभारत सारसंग्रहमु इति कश्चन ग्रन्थः, एषः ग्रन्थः तैः अतएव लिखितः अस्ति। लक्ष्यसंहितारूपः ग्रन्थः पठितुम् अध्येतुं हृदये स्थापयितुं मनसि स्थापयितुं च सा ग्रन्थः अशक्यः एव। सर्वेपि सर्वाण्यपि पर्वाणि पठितुं न शक्नुवन्ति। तेषां लोकोपकारः भवतु इति तेषां संकल्पः, तया संकल्पनया तैः ईदृशः ग्रन्थः तैः रचितः। अन्ये चिन्तयन्ति अरे अयं तु संस्कृतज्ञः अस्ति, अन्यं कमपि विषयं न जानीयादिति। किन्तु तैः धर्मपदमो इति बौद्धशास्त्रीयः अपि ग्रन्थः लिखितः। अर्थात् ते तादृशाः सन्ति मल्टी फेसेटेड पर्सनालिटी, अर्थात बहुमुखं व्यक्तित्वं, बहुमुख प्रतिभा विभूषिताः प्रतिभा भासुराः इमे आचार्याः। आचार्य श्री पुल्लेल श्रीरामचन्द्रुडु महाशयाः, तेषां पुण्यस्मृतौ अस्माभिः इदं व्याख्यानं दीयते इति एतदपि ममापि सौभाग्यमस्ति। अत्र अहमपि अत्र भागभाज अस्मि इति कारणेन ममापि इदम् अत्यन्तं सौभाग्यम्। यद्यपि तेषां चिन्तनं तादृशमस्ति, सर्वकारस्यापि तत्र रेकग्निशन् दत्तमेव अस्ति, मान्यता बहुत्र दत्ता अस्ति। ते पद्मश्री पदवी विभूषिताः, आन्ध्रदेशे आन्ध्र प्रभुत्व सर्वकार प्रतिभा पुरस्कारेण पुरस्कृताः, विश्वभारती पुरस्कारेण पुरस्कृताः, उत्तर प्रदेश संस्कृत अकादम्या पुरस्कृताः, दाल्मिया पुरस्कारेण पुरस्कृताः। अर्थात ते प्रतिदिनं स्वगृहे 16 होराः यावत् सरस्वती समाराधन तत्पराः, केवलं लेखनीम् अनन्तरं च पत्रं ते जानन्ति स्म। ते कथं लिखन्ति स्म इति तेषां शिष्याः जानन्ति। 4 कोणेषु केवलम् अधिकाधिकं 2 सेंटीमीटर मार्जिन भवति स्म तेषां लेखने, किन्तु तेषां लेखन पंक्तिः तथा तत्र लेखन संगच्छन्ति लेखन पंक्तिः, अर्थात सम्यक् युक्ता लेखन पंक्तिः संस्कृत भाषायां, आंग्ल भाषायां, तेलुगु भाषायां च ये तो सम्यक् तेषां सह पठितुं न शक्नोति स्म। अर्थात तेषां लेखनमपि तथा फास्ट, तथा वेगेन ते लिखन्ति।
कथयन्ति तेनैव वेगेन ते लिखन्ति। प्रायशः यदि वयं सर्वाण्यपि पुटानि यदि वयं योजयामः लक्षशः पुटानि तेषां नाम्नि भवन्ति। हस्तलिखितानि पुटानि लक्षशः लक्षपरिमितानि पुटानि तेषां नाम्नि भवन्ति। तादृशाः अत्यन्तं प्रतिभाभासुराः विद्वन्मणयः आचार्याः मयापि सम्प्राप्ताः, परम्परया गुरुत्वेन सम्प्राप्ताः। ते तैः अहं बहु चितः, तिरुपतावपि तैरेव चितः, अन्यत्रापि तैः मम संस्थानेपि चयनं तैरेव कृतमासीत् इति कारणेन अहं तेषां कृपापात्रम् अभवम् इति आत्मनः अपि अहं धन्यताम् अनुभवामि। तेषां स्मृतौ इदं व्याख्यानं तत्र मम अवसरः कल्पितः इति कारणेन अत्र संस्कृतपरिषदः निर्देशकाः ये सन्ति अस्माकं मित्रमणयः, अनन्तरं तेषाम् आचार्याणाम् एतादृशस्य संस्कृतपरिषदः संघटने निर्माणे अत्र सञ्चालने आचार्यया कमला महोदयया सह तैः महान् परिश्रमः विहितः। इत्यपि अत्र अस्माभिः स्मरणीयमस्ति। आचार्य महान्तं प्रयत्नं कृतवती, तथैव अपि एतादृशस्य संस्कृतपरिषदः संघटने परिषदः अग्रे नयने तत्र बहूनां प्रकाशनानां निर्माणे चिन्तने प्रकाशनानाम् अन्तिमकरणे च तैः महान् प्रयत्नः विहितः। संस्कृतपरिषदः एतादृशोन्नतौ आचार्याणां कुलेन श्रीरामचन्द्रो महाशयानाम् अपि अत्यन्तं योगदानम् अस्माभिः अस्मिन् अवसरे स्मरणीयमस्ति। न केवलम् इदं, ते 4 मासान् यावत् तिरुपतावपि श्री वेंकटेश्वर ओरिएंटल संस्थायाः ओरिएंटल निर्देशक पदमपि ते समभूषयन् इत्यपि अस्माभिः अत्र ज्ञातव्यमस्ति। तादृशाः आचार्याः अत्र आन्ध्रदेशे जाताः, आन्ध्रदेशः तैः विभूषितः आसीत् इति पुनः पुनः वारं वारं स्मृत्वा सर्वेभ्यः नमो वाकं समर्प्य अहं विस्तरात् विरमामि। नमस्काराः, प्रणामाः, नमांसि भूयांसि। धन्याः वयं जड्डिपाल् वर्याः पुल्लेल श्रीरामचन्द्रुडु वर्याणां सारस्वत सेवाम् उद्दिश्य भवन्तः प्रायः सम्पूर्णतया अत्र प्रस्तौतुं प्रयतितवन्तः। तस्मिन् विषये वयं सर्वेपि अत्यन्तं धन्याः। यथा भवद्भिः उक्तं बहुमुखीना प्रज्ञा इति, तैः पारसीकलोकोक्तयः इति पारसी भाषायाः लोकोक्तिः संस्कृतभाषया अनूदितवन्तः। एवं आदित्य अप्पय्य दीक्षितकृत आदित्य स्तोत्रव्याख्यानस्यापि तेलुगु भाषया अनुवादं लिखितं, व्याख्यानं लिखितम्। आदौ मया उक्तं बालबोधिनी इति, तस्मिन् विषये क्षन्तव्योऽहं। बालानन्दिनी इति व्याख्या तेषां व्याख्यानस्य नाम बालानन्दिनी इति। एवञ्च आदित्य हृदय स्तोत्रस्य अप्पय्य दीक्षितकृत आदित्य हृदय स्तोत्रस्य श्रद्धरा वृत्तेन 14 श्लोकाः वर्तन्ते। तस्य स्तोत्रस्य कृते अप्पय्य दीक्षितैः स्वयं संस्कृत भाषया भाष्यं लिखितमस्ति। तस्यापि व्याख्यानं तेलुगु भाषया कृतमस्ति अस्माकं गुरुवर्यैः। एवञ्च नाट्यशास्त्रस्य बालानन्दिनी व्याख्यानम्, एवं अनेके ग्रन्थाः। प्रायः सर्वेषां तेषां ग्रन्थानां परिचयः इदानीं भवद्भिः कृतः अस्ति। वयं सर्वेपि धन्याः। अत्र अनेके विद्यन्ते, तेषां सर्वेषामपि चमूकृष्णशास्त्रिवर्याः वर्तन्ते। इदानीम् अहं प्रार्थये चमूकृष्णशास्त्रिवर्यान् अस्मान् उद्दिश्य भाषितुम्।
इदानीं भाषणस्य विषयः नास्ति। अहं तु श्रीमतः विरूपाक्षमहोदयस्य भाषणं श्रोतुम् अपि च श्रीमतां पुल्लेलु श्रीरामचन्द्र महोदयानां स्मरणं सुदृढं कर्तुम् अत्र आगतः अस्मि। पुल्लेलु रामचन्द्र महोदयस्य वाचोयुक्तिः इति वचोयुक्तिः वाचोयुक्तिः पुस्तकं तु अहं मध्ये मध्ये पश्यन् भवामि। अतः तेन कारणेन अपि ततः अहं समये समये लेखनसमये तस्मात् लाभं प्राप्नोमि। अपि च तैः यः स्मृतिः रचिता, काव्यानि रचितानि, ततः तु संस्कृतसारस्वतलोकस्य महान् उपकारः तैः कृतः। अद्य सर्वैः संस्कृतछात्रैः साहित्यक्षेत्रे साहित्यछात्रैः यदि स्वेन कीदृशेन भवितव्यम् इति यदि स्वप्नः दृश्यते तर्हि पुल्लेलु रामचन्द्र महोदय सदृशेन भवितव्यम् इति स्वप्नः द्रष्टव्यः इति निवेद्य मम वचनेभ्यः विरमामि। नमो नमः। धन्याः वयं साधु उक्तं भवद्भिः। इदानीम् अहम् एकम् अंशं स्मरामि। इतः पूर्वं बहुभिः उक्तम्, अत्र मम छात्राः एवं सर्वेपि जानन्ति, तत् स्मरामि। हैदराबाद् नगरे एकस्मिन् समारोहे शृङ्गेरी शङ्करमठे तत्र भवद्भिः श्री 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 शृङ्गेरी मठाधीशैः भारतीतीर्थस्वामी चरणैः एकस्यां सभायाम् एवम् उक्तं, कश्चन पण्डितः, कश्चन जनः भारतीतीर्थस्वामी चरणानां सकाशम् आगत्य एकं प्रश्नम् अपृच्छत् इति। किमित्युक्ते वेदव्यासः एकः एव व्यासः एतादृशान् बहुसंख्याकान् ग्रन्थान् कथं वा रचयितुम् अशकत् इति। तस्य प्रश्नस्य उत्तरम् आचार्यैः भारतीतीर्थस्वामी चरणैः एवम् उक्तमिति तैः तस्यां सभायाम् उक्तं। भवान् हैदराबाद नगरवासी वा? हाँ, हैदराबाद नगरवासी एव। भवान् पुल्लेल श्रीरामचन्द्रुडुवर्यं जानाति वा? कदापि तस्य महोदयस्य नाम श्रुतं वा? श्रुतं। पुल्लेल श्रीरामचन्द्रुडुवर्येण एकेन एव एतावत् पर्यन्तं प्रायः 50-100 ग्रन्थाः रचिताः। इदानीम् अस्माकं सविधे वर्तन्ते, ते हैदराबादे वर्तन्ते। यदि एकेन पुल्लेल श्रीरामचन्द्रुडुवर्येण 50-100 ग्रन्थाः रचिताः इत्युक्ते किमर्थं तत्र सन्देहः भवतां कृते? भगवान् व्यासः तादृशान् ग्रन्थान् व्यरचयति इत्यत्र भवतां कृते सन्देहः किमर्थम् इति। श्री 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 भारतीतीर्थस्वामी चरणैः साक्षात् हैदराबाद नगरे एकस्यां सभायाम् एवम् उक्तमासीत्। धन्योऽस्मि। इदानीम् अत्र आचार्य शशिरेखा वर्या विराजते। शशिरेखा महोदया गुरूणां सकाशात् साहित्यशास्त्रम् एवञ्च वेदान्तशास्त्रम् अधीतवती। तान् इदानीं प्रार्थये स्व अभिप्रायं वक्तुं। शशिरेखा महोदये वर्तन्ते वा? शशिरेखा महोदये, मैडम शशिरेखा शशिरेखा महोदये अस्तु, पुनः आगमिष्यति सा। अस्मिन् समये इदानीम् अस्मान् अद्यतन अतिथिरूपेण अत्र सम्प्राप्ताः नारुमञ्चि अनन्तकृष्ण महोदयाः, संस्कृत समुपासकाः, न्यायशास्त्रकोविदः,
तान् इदानीम् अहं प्रार्थये स्वविचारं प्रकटीकर्तुम्। नमो वः मंचे विराजमानान् महाशयान् हार्दं नमस्कृत्य अग्रे तेलुगु भाषायां वक्तुमिच्छामि यदि निदेशकवर्यः अनुमति दास्यति चेत्। अस्तु। వేదికను అలంకరించిన పెద్దలు సంస్కృత పరిషత్ నిదేశకులు ప్రొఫెసర్ కె నీలకంఠం గారికి, ఈనాటి ఉపన్యాసకులు మహర్షి సాందీపని వేద విద్యా ప్రతిష్టానం నిర్దేశకులు అయిన ఆచార్య శ్రీ విరూపాక్ష జడ్డిపాల్ మహోదయులకు, శ్రీ చెము కృష్ణమూర్తి శాస్త్రి గారికి, ఇంకా ఇక్కడ ఉన్నటువంటి అనేకమైనటువంటి పెద్దలందరికీ కూడా నమస్కారం సమర్పించుకుంటూ, అదేవిధంగా జూమ్ మాధ్యమంలో ఈ కార్యక్రమంలో భాగస్వామ్యం వహిస్తున్న పెద్దలకు, నా సహాధ్యాయులకు, మిత్రులకు అందరికీ కూడా నమస్కారం. పద్మశ్రీ బిరుదాంకితులు మహామహోపాధ్యాయులు ఆచార్య పులిజల శ్రీరామచంద్రుడు గారి సారస్వత సేవ అనే అంశంపై వారి స్మృత్యర్థము ఈ ఉపన్యాసం ఏర్పాటు చేయటం అన్నది చాలా ఆనందకరమైనటువంటి అత్యంత ఆవశ్యకమైన అంశము కూడా. ఆవశ్యకము ఎందుకో తర్వాత చెప్తా, ఆనందకరం ఎప్పుడైనా అనుభవించవచ్చు. సంస్కృత భాషని ఒకవేళ చూడదలుచుకున్నట్లయితే 3 స్తరాలలో చూడొచ్చు. ఒకటి సామాన్యమైన లౌకికమైన సంస్కృతం, రెండవది కావ్య భాష అంటే సాహిత్యంలో ఉంటుంది, మూడవ స్తరము శాస్త్రీయమైన భాష. ఈ 3 భిన్నమైన స్తరముల్లో ఉంటాయి. అన్నీ అందరూ నేర్చుకోవాల్సిన ఆవశ్యకత లేదు. కాకపోతే నేటి సమాజంలో శాస్త్రీయమైన భాషలో ఉన్న కాఠిన్యాన్నో సంక్లిష్టతను చూపిస్తూ లౌకిక సంస్కృతాన్ని దూరం చేస్తున్నారు అన్నది నా ప్రగాఢ విశ్వాసము, నమ్మకము, అనుభవము కూడా. అయితే శ్రీ పుల్లల శ్రీరామచంద్రుడు గారు ఇందాకనే వారు చెప్పినట్టు 180 గ్రంథాలు రాశారు. ఇందులో మామూలు సంస్కృతానికి పనికొచ్చే ఉన్నాయి, కావ్య భాష అలంకార శాస్త్రానికి సంబంధించిన గ్రంథాలు ఉన్నాయి, అలాగే శాస్త్రీయమైన భాషతో అవగాహన చేసుకునేందుకు వీలుగా అది యోగా పతంజలి యోగ సూత్రాలే కానివ్వండి, సాంఖ్య కారికలే కానివ్వండి, ఏదైనా కానివ్వండి, అవన్నిటికి కూడాను వారు శాస్త్రీయమైన భాషకి, కావ్య భాషకి, లౌకిక భాషకి కూడా ఎవరికి కావలసిన భోజనం వారికి వడ్డిచ్చే ఏర్పాటు చేసినటువంటి మహామహితాత్ములు కనుక వారిని స్మరించటం అత్యావశ్యకము. ఈ రోజు ఉభయ తెలుగు రాష్ట్రాల్లో ఎంఏ ఎవరైనా పాస్ అయ్యారు సంస్కృతంలో అంటే వారి గ్రంథమును పరిశీలించకుండా పాస్ అయ్యాను అని చెబితే ఏమీ అనుమానం లేకుండా అది అబద్ధం అనేయండి. ఇది వారు సంస్కృతానికి చేసిన సేవ. అంచేత అలాంటి పుల్లల శ్రీరామచంద్రుడు గారిని తలుచుకోవటం అన్నది చాలా ప్రధానమైన విషయం. ఇక ఇప్పుడే మన నిదేశకులు నీలకంఠం గారు చెబుతూ, జగద్గురువులు నువ్వు హైదరాబాద్ పోయి చూడవయ్యా, పుల్లల శ్రీరామచంద్రుడు అని ఆయన రాశారు ఇన్ని పుస్తకాలు అని చెప్పారన్నారు. అసలు ఇన్ని పుస్తకాలు ఎలా రాశారు, అలా రాయటానికి ఆయనకి శక్తి ఎక్కడొచ్చింది అన్న చిన్న విషయాన్ని నేను విన్నది. ఇందులోని నిజానిజాలు నాకు తెలియవు, కానీ నేను విన్నది నిజము అని పరిపూర్ణముగా నమ్మి చెబుతున్న మాట. వారు నిద్ర లేచిన వెంటనే కనీసం 20 పేజీలు రాస్తే కానీ, ప్రెస్కి పంపితే కానీ తర్వాతి నిత్యకృత్యాల్లోకి వెళ్ళేవారు కారట. మిగతా పనులు చూసుకుని తర్వాత చదువుకోవడం అవన్నీ చేసుకుని విద్యార్థులు ఎవరైనా వస్తే పాఠనం అన్ని చేసి సాయంత్రం ప్రెస్ నుంచి వచ్చింది ప్రూఫ్ రీడింగ్ చేస్తే కానీ ఆ 20 పేజీలకి తర్వాత భోజనాదులకి ఉపక్రమించేవారు కారట. ఇక్కడ విషయం ఏంటంటే సాహిత్య సేవ చేయటానికి అందులో ఆయనకున్న స్వార్థం పాలు ఎంత? శూన్యం. ఎందుకంటే ఈ సాహిత్యము ఈ రోజు నేను చదువుకున్నప్పుడు నా పెద్దలు చదువుకున్న దానికన్నా స్థాయి తగ్గుతూ వస్తుంది. ఇలాంటి స్థాయి ఉత్తరోత్తర ఇంకా తగ్గుతుందేమో, కనుక గ్రంథాలని తర్వాతి తరాలకు అందించాల్సిన బాధ్యత నా మీద ఉన్నది అనే భావన అయి ఉంటుంది. ఇలాంటి యజ్ఞాన్ని వారు చేశారు. ఇది యజ్ఞము అని ఎందుకు అంటున్నానంటే
యజ్ఞం అనండి, వ్రతం అనండి. వ్రతము అంటే ఎన్ని కష్టాలు వచ్చినా ఇబ్బంది పడకుండా దాన్ని ఆచరించేదే వ్రతము. అలాంటి వ్రతి అయి ఆయన ఇలాంటి గ్రంథ రచన చేశారు. ఆయన చేశాడు, అయిపోయింది, నమస్కారం పెట్టాం, మన బాధ్యత అయిపోయింది అనుకోవటం కాదు ఇక్కడ. దాని నుంచి మనం ఏం నేర్చుకున్నాము? నేను గ్రంథాలు రాయలేనండి, నా వల్ల కాదు, సంతోషం, నష్టం లేదు. కానీ వారు రాసిన గ్రంథాలు ఉన్నాయి కదా, వారు రాసిన సాహిత్యం ఉంది కదా, అలా వారిలా రాయకపోయినా రోజుకి 20 పేజీల వంతున వారి సాహిత్యాన్ని చదువుకుందాం అనే ఒక వ్రతాన్ని గనక ఎవరైనా ఈ రోజు ఈ మాట విని స్వీకరిస్తే నేను ధన్యుణ్ణే. ఎందుకంటే ప్రస్తుతములో నేను చేస్తున్నటువంటి పని అదే. నేను రాయలేను, కానీ వారి గ్రంథాలు ప్రస్తుతం ధ్వన్యాలోకం చదువుతున్నా, తర్వాత బహుశా కావ్య ప్రకాశ చదవచ్చు, తర్వాత బహుశా పాతంజలి యోగ సూత్రాలు ఏం చదువుతానో నా ఇష్టం. మీ ఇష్టం వచ్చినట్టు మీరు చదవండి. కానీ ఆయన సాహిత్యం ప్రతిదీ కూడా ప్రతి వారు చదవగలిగితే అంతకు మించిన సంస్కృత సేవ మనం ప్రస్తుతానికి చేయాల్సిన పని లేదు. అయితే నాకు అసలు సంస్కృతం రాదండి, మరి నేను ఎట్లా చదువుతాను గ్రంథాలు అంటే, వారు చేసిన మరో మహోపకారం ఏంటంటే చాలా గ్రంథాలలో మూలమిచ్చారు, దానికి అర్థతాత్పర్యాలు ఇచ్చారు, తెలుగులో వ్యాఖ్యానం ఇచ్చారు. అయితే వ్యాఖ్యానం ఎంత గొప్పగా ఉంటుంది అంటే మూల వాక్యానికి అనుగుణముగా మనకి తెలుగు చదువుకుంటే సంస్కృత వాక్యం చదువుకుంటే ఒకేలా అనిపించేలా నడిచేటువంటి భాషని వారు అనుసరించారు. ఈ విధంగా మనకి సంస్కృతము వారు పక్క నుండి నేర్పిస్తున్నారు అని మనం తెలుసుకోవచ్చు. ఏమండి, తెలుగులో ఇన్ని గ్రంథాలు రాయాల్సిన ఆవశ్యకత ఉందా? సంస్కృతకి నాగరలిపి ఉంది కదా, అందులో మనం చదువుకోవచ్చు కదా అని ఎవరైనా అనుకుంటారేమో. కాదు. ఇప్పుడే విరూపాక్ష మహాశయులు వారు ఒక మాట చెప్పారు. ఏమని చెప్పారంటే, అనేకమైనటువంటి స్థానికమైన భాషలలోకి ఈ గ్రంథాలన్నీ రావాల్సిన ఆవశ్యకత ఉన్నది అని అన్నారు. అయితే మనకి తెలియని విషయమో, చాలా మందికి తెలిసిన విషయం, పెద్దలకు తెలిసిన విషయం, నాకు ఈ మధ్య తెలిసిన విషయం, దేవనాగర లిపిలో సంస్కృతము రాయాలి అనేటటువంటి నిర్ణయము చాలా ఈ మధ్య కాలంలో జరిగింది. అంటే 1930 ఆ ప్రాంతంలో జరిగింది అని నేను విన్నా. మరి దానికి ముందు ఎలా ఉండేదండి అంటే అసలు సంస్కృతానికి లిపే లేదు. మరి అంటే ఇంకొక ఆశ్చర్యకరమైన విషయం ఏంటంటే, మనము ఎడమ నుంచి కుడికి రాయటం మనకు అలవాటు. సంస్కృతం కూడా అలాగే రాస్తాం, దేవనాగరి కూడా అలాగే రాస్తాం. కానీ కుడి నుంచి ఎడమకి అరబిక్ అవి రాసినట్టుగా ఖరోష్టి అనేటటువంటి ఒక లిపి ఉండేది సంస్కృత భాషకి. అందులో అనేకమైన గ్రంథాలు కూడా ఉన్నాయి అని ఎంతమందికి తెలుసు? అలాగే మంగోలియన్ గలిక్ అనేటువంటి ఒక వర్షంలో సాంస్క్రిట్ ని అంటే సంస్కృతాన్ని పైనుంచి కిందకి రాసేవాళ్ళట. ఇక భారతీయమైనటువంటి బ్రాహ్మీ లిపుల్లో అనేకమైనటువంటి ఉన్నాయి, సుమారుగా 40 లిపులు ఉన్నాయి అని అన్నారు. అంటే ప్రధానంగా చూస్తే కనుక దేవనాగరి, బెంగాలీ, గుజరాతీ, ఒరిస్సా, కన్నడ, తెలుగు, మలయాళం ఇత్యాది అనేక భాషల్లో సంస్కృతం రాయబడి ఉంది. గ్రంథాలిపి అనేది తమిళనాడు ప్రాంతంలో ప్రసిద్ధం. అట్లాగే శారదా లిపి అని కానీ, రంజనా లిపి అని కానీ, నేవార్ లిపి అనేది నేపాల్ ప్రాంతంలో ప్రసిద్ధం. తిరుహుత, తిరగలరి ఇట్లాంటి రకరకాలమైన సింహల, నందినాగరి, సిద్ధం ఇట్లాంటి అనేకమైనటువంటి లిపులు ఉన్నాయి సంస్కృత భాషకి. ఆ తెలిసిన వాళ్ళు అవి చదువుతున్నారు. మరి మన తెలుగు నేర్చుకున్న వాళ్ళకి ఆ లిపులు రాకపోతే, దేవనాగరి లిపి రాకపోతే వాళ్ళు ఈ సాహిత్యాన్ని, ఈ జ్ఞాన భండాగారాన్ని వదిలేసుకోవాల్సిందేనా? వదులుకోకూడదు అని ఋషితుల్యులు పుల్లెల శ్రీరామచంద్రుడు గారు దీక్షాబద్ధులై ఇలాంటి యత్నము చేసి మనకి ఒక గొప్ప భాండాగారాన్ని అందించారు. కనుక వారిని స్మరించుకుంటూ మనం ముందుకు వెళ్ళడం అనేది అత్యంత ఆవశ్యకమైన విషయాన్ని భావిస్తూ ఇలాంటి అద్భుతమైన కార్యక్రమం చేసిన సంస్కృత అకాడమీ వారికి మరొక్కసారి నమస్కారాలు చెబుతూ, నా వైశిష్ట్యం ఏమిటి అంటే అందరూ సంస్కృతంలో మాట్లాడితే నేను తెలుగులో మాట్లాడా, అదే నా వైశిష్ట్యం. అంతకు మించి నాకు విశిష్టత లేదు. వారి అభిమానమే నా వైశిష్ట్యం. ఇకపోతే ఒక చిన్న అభ్యర్థన ఈ సభాముఖంగా చేయడం ఏంటంటే, పుల్లల శ్రీరామచంద్రుడు గారి
అన్ని రచనలు కూడా మన సంస్కృత అకాడమీలో ఒక సపరేట్ ర్యాక్ లో పెట్టినట్లయితే మాలాంటి వారికి ఎప్పుడైనా వాడుకునేందుకు ఉపయోగపడుతుందని ప్రార్థిస్తూ ఈ అవకాశం ఇచ్చిన పెద్దలందరికీ మనస్ఫూర్తిగా నమస్కరిస్తూ స్వస్తి సర్వేషాం సన్మంగళాని భవంతు. ధన్యవాదాः अनन्तकृष्णमहोदयाः। यथा भवद्भिः उक्तं तस्मिन् विषये अस्माभिः बहुधा प्रयत्नं क्रियते। आचार्यवर्याणां गुरुवर्याणां श्रीरामचन्द्रवर्याणां ग्रन्थानां सर्वेषाम् अपि एकत्र आनयनं तदर्थं वयं प्रयत्नं कुर्मः। विरूपाक्ष जड्डीपाल महाशयाः वदन्तः आसन् तेषां श्रीरामचन्द्रवर्याणां सामाजिक सेवा सेवामुद्दिश्य सारस्वत सेवामुद्दिश्य वदन्तः अनेकेषां ग्रन्थानाम् उदाहरणं तैः प्रदर्शितमस्ति। इदानीम् अनन्तकृष्ण महोदयाः अपि वदन्ति स्म। गुरुवर्याणां दिवसकार्यक्रमः एवम् आसीत्। प्रातः 6 वादनात् 9 वादनपर्यन्तं लेखनं, तदनन्तरं 10:30 वादने विभागं संस्कृत विभागं प्रत्यागत्य तत्र बोधनादिकं कृत्वा पुनः 2:30 संस्कृत परिषदं प्रत्यागत्य तत्र परिषदि रिसर्च स्कॉलर्स परिशोधक छात्राः ये अवर्तन्त ते सर्वेपि अत्र आगत्य तेषां महोदयानां पुरतः उपविश्य तेषां सर्वेषामपि तैः यद्यत् लिखितं तत् सर्वम् अपि तस्य महोदयानां सकाशे विमर्शः। तदनन्तरं पुनः 5 वादने सुरभारती समिति इति वर्तते उस्मानिया विश्वविद्यालयस्य प्राङ्गणे। 5 वादने तत्र गच्छन्ति स्म। 5 वादनात् 7 वादनपर्यन्तम् एवं सुरभारती समित्यां संस्कृतसेवा। तदनन्तरं गृहं गत्वा पुनः प्रातः यत् उट्टङ्कणाय दत्तं तस्य पुनः परिवेषणम्। एवम् आसीत् तेषां कार्यक्रमः, गुरुवर्याणां कार्यक्रमः। जडीपाल महाशयानां वचांसि श्रुत्वा अहम् अत्यन्तम् आनन्दम् अनुभवम्। इदानीं शशिरेखा महोदया अत्र विराजते, ताः अहं प्रार्थये। मैडम शशिरेखा महोदय। नमस्सभायै। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अद्य महत्प्रमोदस्थानं यतोहि गुरुस्मरणं सञ्जातं सर्वैरपि। तेषां तत्र कार्यक्रमाणां विषये रचनानां विषये वा वक्तुं तत्र दर्पणे पर्वतस्य प्रदर्शनं भवति। अतः येन केनापि यद्यपि यत्किञ्चित् वा उक्तं तत्र पुनः महत् शिष्यते विशिष्यते इति मम अभिप्रायः। यतोहि नीलकण्ठं महाभागाः किमपि वक्तव्यम् इति माम् आदिष्टवन्तः। अतः किञ्चिदिव वक्तुमिच्छामि, किन्तु साम्प्रतमेव मया जड्डीपाल महाभागानां प्रसङ्गः श्रुतः। अतीव समीचीनतया बहूनां ग्रन्थानां तत्र विश्लेषणात्मकं परिचयः दत्तः, सुष्ठु व्याख्यातं तैः। मम हार्दिक अभिनन्दनानि तान् प्रति समर्पयामि। साम्प्रतमेव अनन्तकृष्ण महाभागानां तत्र वचांसि श्रुत्वा तु मम मनसि हर्षः सञ्जातः। यतोहि अतीव संक्षेपेण कर्तव्यं सूचितं तैः, सुष्ठुक्तं लिपीनां विषये अपि। यतोहि बहुकालात् पूर्वम् अपि संस्कृतभारतस्य तत्र प्रतयः आन्ध्रभाषालिप्यां तत्र लभ्यन्ते। अतः तत्र
संस्कृतभाषा कृते तत्र लिपीनाम् एवम् अस्तु इति नियमः नास्ति। यतोहि सार्वजनीना भाषा, अतः तत्र लिपयः अपि एवमेव सन्तु इति अहं मम आकाङ्क्षां प्रकटयामि। एवमेव नीलकण्ठमहाभागै तु प्रयत्नाः क्रियन्ते, न तु प्रयत्नः, किन्तु वारं वारं पौनपुन्येन कार्यक्रमाणाम् आयोजनं तथा अहर्निशं, यद्यपि करोना कृते लाक्डौन् अस्ति, किन्तु अकाडेमी पक्षतः यानि कार्यक्रमाणि प्रचाल्यन्ते तत्र तु नैरन्तर्यमेव दरीदृश्यते। एवमेव सञ्चालयन्तु इति अहं नीलकण्ठं सर्वदा मनसा अभिनन्द्य एवमेव तत्र अस्माभिः चरितव्यम् इति आशास्य अहं विरमामि। धन्यवादाः महोदये। गुरुवर्याणां कृपावशात् सम्यगेव चलिष्यत्यपि। एवं सुब्रह्मण्य अग्रे चालयतु। सर्वेभ्यः धन्यवादाः। इदानीं कार्यक्रमस्य औपचारिक धन्यवादसमर्पणार्थम् अहम् अस्माकं संस्कृतपरिषदः उपनिदेशिकां वरलक्ष्मी महोदयाम् आकारयामि। महोदये धन्यवादसमर्पणं करोतु। नमस्सभाये। वयं पुल्लेल श्रीरामचन्द्र महोदयस्य स्मृतिव्याख्याने सम्मिलिताः स्मः। सारस्वती सेवा, पुल्लेल श्रीरामचन्द्र महोदयानां सारस्वती सेवा इति व्याख्यानम् आयोजितम्। तेषां पुल्लेल श्रीरामचन्द्र महोदयानां प्रतिभा प्रदर्शनम् अथवा सारस्वत सेवा नाम एकघण्टा काले करदीपिकया भास्कर प्रदर्शन तुल्यं भवति। तथापि प्रज्ञाशालिनः सन्ति अस्माकं व्याख्यातारः श्रीमन्तः जटिपाल महोदयाः, अतः ते तादृशस्यापि प्रतिभा भास्करस्य प्रदर्शनं कर्तुं कृतकृत्याः जाताः इति कथने नास्ति अतिशयम्। तेभ्यः अस्माकं संस्थापक्षतः हार्दं धन्यवादं वितरामि। अस्माकं कार्यक्रमस्य विशिष्टातिथयः सन्ति अनन्तकृष्णवर्याः। तेपि पुल्लेल श्रीरामचन्द्र महोदयानाम् अनुवादसाहित्यस्य महत्त्वं अस्मान् बोधितवन्तः, बहुमूल्यसूचनाः अपि दत्तवन्तः। तेभ्यः अपि अहम् अस्माकं सर्वेषां पक्षतः कृतज्ञं समर्पयामि। अस्माकं निदेशकाः सर्वदा संस्कृत अकाडेम्याः उद्धरणे समर्पितजीवनाः सन्ति। कीदृशानि व्याख्यानानि आयोजनीयानि, के कार्यक्रमाः आयोजनीयाः, येन अयं कार्यालयः अभिवृद्धिपथं गच्छति इति सततं चिन्तयन्ति। एतादृशं बहुमुख प्रयोजनकारी कार्यक्रमम् आयोजितवन्तः। तेभ्यः अस्माकं सर्वेषां श्रोतॄणां पक्षतः हार्दं धन्यवादं समर्पयामि। अस्मिन् कार्यक्रमे वैदिकी प्रार्थनया लौकिकी प्रार्थनया अस्माकं सर्वेषां मोदं जनितवन्तः जोशी भरद्वाज वर्यः, मंजीरा वर्या च। ताभ्याम् अहं कृतज्ञं निवेदयामि। ये विद्वांसः अत्र समुपस्थिताः, तेभ्यः अपि अहं कृतज्ञं निवेदयामि। यज्ञेन तपसा कर्म च अनुवादस्य स्यात् समम् इति अनुवादस्य कर्म यज्ञतुल्यं तपसा तुल्यम् इति राधावल्लभ त्रिपाठिवर्याः अनुवादशास्त्रमिति लघुग्रन्थे
अवोचन् तत्तुल्यम् अस्ति पुल्लेल श्रीरामचन्द्रवर्यैः कृतम् अनुवादसाहित्यम्। मम कर्तव्यमस्ति अस्मिन् कार्यक्रमे केवलं धन्यवादसमर्पणं, तथापि किञ्चित् विवक्षुरस्मि, यतोहि पुल्लेल श्रीरामचन्द्रवर्याः मां प्रत्यक्षतया न बोधितवन्तः, किन्तु तेषां साहित्येन परोक्षतया मां सदा बोधयन्ति। अतः एतद् वक्तुमिच्छामि, मूलं काव्यं पुष्पं परिमलसदृशा भवन्ति अनुवादाश्च। साहित्यस्योद्याने रसिकभ्रमराः सदा तृप्ताः इति अनुवादशास्त्रे ग्रन्थे राधावल्लभ त्रिपाठिवर्याः एवं मूलकाव्यं पुष्पसदृशं चेत् अनुवादाः परिमलसदृशाः, अनन्तरं पाठकाः रसिकभ्रमराः तृप्ताः इति अवोचन्। तथैव पुल्लेल श्रीरामचन्द्रमहोदयैः ये ग्रन्थाः अनुदिताः ते परिमलसदृशाः, मूलसंस्कृतग्रन्थाः पुष्पतुल्याः। वयं सर्वे तेलुगुपाठकाः रसिकभ्रमराः, वयं सदा तृप्ताः। तेषां एतत् साहित्यम् आदृत्य एव अहं मम शोधकर्मणि अनन्तरं बोधनकर्मणि च कृतकृत्या। इदानीमपि अहम् अनुसन्धानक्षेत्रे कार्यं विधास्यामि। तत्रापि अहम् अधिकतया पुल्लेल श्रीरामचन्द्रमहोदयानां साहित्यम् आश्रित्य एव सफला भवामि इति निवेदयितुमेव एतम् अवसरं प्राप्य सर्वानपि निवेदयामि। एतावदुक्त्वा अहं विरमामि। धन्यवादः। सर्वेभ्यः महद्भ्यः धन्यवादाः। कार्यक्रमोऽयं सम्पन्नः। मङ्गलाचरणेन वयं शान्तिपाठेन कार्यक्रमस्य समापनं कुर्मः। श्रीगुरुभ्यो नमः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। धन्यवाद। धन्यवाद।